గోవింద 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 कांताय कल्याण निधये निधयेर्तिनां श्रीवेंकट निवासाय श्रीनिवासाय ते नमः। हरि ओम। श्री गोविंद गोविंद गोविंद। अद्य श्री भगवतो महापुरुषस्य श्री महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्थे श्री श्वेतवराहकल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखंडे शताब्दे मेरोः दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे वेंकटाचले श्री श्रीनिवास स्वामिनः दिव्य सन्निधौ अस्मिन् देशे वर्तमानेन व्यावहारिक चांद्रमानेन प्रभवादि षष्ठी संवत्सराणां मध्ये शुभनक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां अस्यां शुभतिथौ श्री श्रीनिवास स्वामिनः प्रीत्यर्थम मम गोत्रोद्भवस्य భక్తులందరూ కూడా మీ యొక్క గోత్రం చెప్పుకోవాలి. నామధేయస్య ఇప్పుడు మీ యొక్క పేరు చెప్పుకోవాలి. ధర్మపత్ని సమేతస్య ఇప్పుడు మీ భార్య పేరు చెప్పుకోవాలి. సహ కుటుంబానాం ఇప్పుడు కుటుంబ సభ్యుల పేర్లు కోరికలను ప్రార్థనలను స్వామివారికి విన్నవించుకోవాలి. सह कुटुंबानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्याणां अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध पुरुषार्थ फलसिद्ध्यर्थं इष्ट काम्यार्थ सिद्ध्यर्थं श्री श्रीनिवास स्वामिनः करुणाकटाक्ष वीक्षण परिपूर्ण सिद्ध्यर्थं लोकक्षेमार्थं श्रीभूमिनीला समेतस्य श्री श्रीनिवास स्वामिनः कल्याणोत्सवं
శ్రీ వైఖానస దివ్య ఆగమోక్త ప్రకారేణ అహం ఆచార్యముఖేన కారయిష్యే సర్వం శ్రీ శ్రీనివాసార్పణమస్తు. हरि ओं नमस्वसे नमस्पतये नमस्सखीनां पुरोगानां चक्षुषे नमो दिवे नमः पृथिव्यै सप्रथमां मे गोपायां हेभ्यः समासदः तानिन्द्रियावदक्कुनो सर्वमागरुपासतां श्रीलक्ष्मीनारायणाभ्यां नमः. श्रीमते विकनसे नमः. मृगमरीचत्रिकस्यवेभ्यो नमः. ब्रह्मा पुनातो निरुपमगुण सिंधुर नित्य लक्ष्मी समेतो निखिलवेद्यो निस्तुलो वेंकटेशः निजचरण समर्चा सक्त भक्तौ करक्षी निवृतगे मे स्वांग्रभक्तिन् विदन्वन् शुक्लां भरधरं विष्णुं शिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे देङ्ग्रेकं स्मरामि. श्रौतस्मार्तादिकं कर्म निखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विकनसे नमः. श्रीलक्ष्मीवल्लभारम्भां विकनो मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां. भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतानुगृहीतो भगवतानुध्यातो भगवन् ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवानुन्मितां प्राणानागम्य. अस्यां श्रुतौ श्रीभगवदाज्ञया भगवत्कैङ्कर्यरूपं श्रीमन्नारायण प्रीत्यर्थं वसुदेव देवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमद्गलाण्डकोटि ब्रह्माण्डनायकस्य शेषाचलनिवासिनः श्रीभूमिलीलासमेत श्री श्रीनिवासस्वामिनः प्रीत्यर्थं श्रीवैकानसभवच्छास्त्रोक्तमार्गेण लोककल्याणार्थक्रियमाण वैवाहिकमहोत्सवकर्माङ्गं सद्योङ्कर्माङ्गं रक्षाबन्धकर्माङ्गम् उपासनाग्नौ आघारकर्माङ्गं माङ्गल्यार्धनकर्माङ्गं प्रधानहोमकर्माङ्गं राजहोमकर्माङ्गं सर्वोपकरणसद्यर्थं वृद्ध्यर्थं सर्वत्र प्रोक्षणार्थं पुण्यावाचनं करिष्ये. आवदौ विश्वक्सेनाराधनं करिष्ये. रदङ्गं करकादनं करिष्ये. ओं धारासप्तसुषमानदेशो सरत्सरित्स परिपूर्णदेशो अपोभिघ्नन् प्रतिभादेशोत्ताकं सुरगं शर्मां हितमावस्यवा श्रुतमा शान्ता शान्तमा शुभा श्रुतमा पूता पूतमा पुण्या पुण्यतमा मेद्या मेद्यमा अमृता अमृतसाः पूता ब्रह्मवित्रेण पूता सूर्यस्य रश्मिभिः. ओं ये ते शतं वरुणगे सहस्रं व्यक्तिका पाशावृताः पुरुत्रा तेभ्यो निन्दस्य विष्णुर्विश्वे देवा अमुञ्चमृतस्य करके पाञ्चभौतिकमावाहयामि वरुणमावाहयामि प्रजयसमावाहयामि रक्ताम्बरमावाहयामि धनुस्प्रियमावाहयामि वरुणाग्रमः इदमासनं वरुणाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि याचमनीयं समर्पयामि वरुणाग्रमः पुण्यपुष्पैः पूजयामि वरुणाग्रमः गुरुहारं ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि. विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसमन्वितं प्रजापतिं सृजयितुं सुपुष्परतवाहनं पुमाग्नेयोगस्मात् जामहेत्ता विश्वे सदा त्वं मयितो ऋषम्भो विरन्ते विदत्तां प्रेषामधीशोपदानामनादिः यामेशस्तां दलितां ददातो पद्माकारमण्डले वां विषक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानपायनमावाहयामि तत्पत्नीं स्तोत्रवतीमावाहयामि वाणेजयामावाहयामि. विश्वक्सेनाग्रमः इदमासनं विश्वक्सेनाग्रमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि. विश्वक्सेनाग्रमः पुण्यपुष्पैः पूजयामि विश्वक्सेनाग्रमः गुरोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि. त्वमन्याहं करोमि कुरुष्व सुदप्रोक्षतम् अस्तो प्रजापति प्रगतां भगवान् प्रजापतिः साम्यन्तघोराणि साम्यन्तपापानि साम्यन्त्वादीतकः शुभानि वर्धन्तां शुभानि साम्यन्तघोराणि साम्यन्तपापानि साम्यन्त्वादीतकः
शुभानि वर्धन्तां वर्धन्तां शुभानि साम्यन्तघोराणि साम्यन्तपापानि साम्यन्त्वादितयः शुभानि वर्धन्तां शुभानि ओमतो देवा अवन्तनागतो विष्णुविचक्रमे पृथिव्या सप्तदाभिः इदं विष्णुविचक्रमे त्रेधानितदे पदं समूढमस्य वाकं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि वस्यतगतो अवतानि वस्पते इन्द्रः सगज्जस्सखान् तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवचक्षुरादतं तद्विप्रासाय पण्यवो जाग्रवाकं वत्सविन्दते विष्णोर्यत्परमं पदं भद्रं कन्नेभिः शृणुयामदेवा भद्रं पश्येमाक्षविचत्राः स्थिरैरङ्गैः स्तनोभिर्विषेमदेवगितं यदायुः विषमिन्नसरतो अन्तिदेवागत्तानश्चक्राजरसं तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मद्यारीषता गर्गन्तोः अदित्योऽन्तरिक्षमदर्माता सवितास्य पुत्रः विश्वे देवादिपञ्चजनामैतज्जर्जनित्वं यत्पुण्यं नक्षत्रं यदा वै सूर्यवदेति अथ नक्षत्रण्यते यावत् सूर्यो गच्छेत् यत्र गण्यं पश्येत् तावत् गुर्वीत गत्कारी स्यात् पुण्याय कुरुते प्राणानागम्य अस्यं श्रोतो सिंहासनः वैवाहिकमहोत्सकर्माङ्गं पुण्याकणे पुण्यां भवन्तो ब्रवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो ब्रवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो ब्रवन्तो पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृत्रस्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्षोरिष्टमस्मृतदातो प्राणानागम्याम् अस्यां श्रोतो सिंहासनः वैवाहिकमहोत्सकर्माङ्गं पुण्याकर्णे पुण्यां दस्तं भवन्तो ब्रवन्तो कर्मणे स्वस्ति पुण्यां दस्तं भवन्तो ब्रवन्तो कर्मणे स्वस्ति पुण्यां दस्तं भवन्तो ब्रवन्तो कर्मणे स्वस्ति रुद्ध्यास्महव्ये नमसो मसज्ञा मित्रन्दमध्यगन्नो अस्तु अनुराधा नविषा वर्धगन्तः हृदञ्जीवमृतस्वीराः प्राणानागम्याम् अस्यां श्रोतो वैवाहिकमहोत्सकर्माङ्गं पुण्याकर्णे पुण्याहं वृद्धिं भवन्तो ब्रवन्तो कर्मर्जितां पुण्याहं वृद्धिं भवन्तो ब्रवन्तो कर्मर्जितां पुण्याहं वृद्धिं भवन्तो ब्रवन्तो कर्मर्जितां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोगिष्टां योपवस्थानभोज्यसातनाम् आपो जनिगताचनः पवमानस्वर्जनः पवित्रनिदर्शनिः यः पोतासपनातमां पणन्तु मादेव जनाः पणन्तमनबोधिगां पणन्त विश्व आगमः चतवेद पवित्रवते पवित्रेण पुनाहिमां शुक्रेण देवतीच्यद अग्ने कृत्वा कृतो कुम्भृणो एते पवित्रमक्षुषीम् अग्नेवदमन्तरां ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेण च इदं ब्रह्म पुनीमहे वैश्वदेवे पुणते दैव्याघाते यस्ये वक्वे स्तनवो वीतपृष्ठाः तयां समाद्येषो वयज्ञस्यामदगौरगीणां वैश्वनरस्विर्मा पुनातो वातप्राणेणे शिरोमयो भूः ज्यावा पृथिवीपगसापगोभिः कृतावरी यज्ञिगे मा पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवन्नभिः आग्ने दक्षैः पुनाहिमां येन देवा अपुनतां येनापो दिव्यङ्गसः तेन दिव्येण ब्रह्मणाम् इदं ब्रह्म पुनीमहे यः पावमानीरद्येति त्रिभिस्सम्मृतकंसं सर्वकं सबूतमश्नाति स्वैतं मातरिष्वणां पावमानीर्यो अद्येति त्रिभिस्सम्मृतकंसं तस्मै सरस्वती दुःखे क्षीरकं सर्पिर्मदोदकं पावमानी स्वश्चगनी हृतगाही पगस्वती त्रिभिस्सम्मृतोरसः ब्राह्मणे शमदकं विदं पावमानीर्दिशन्तनः इमं लोकमदो अमं कामान् समर्दयन्तनः देवैर्देवैः समावृताः पावमानी स्वश्चगनी सुतगाही कृतश्चनः त्रिभिस्सम्मृतोरसः ब्राह्मणे श्रवतम विदम येन देवा पवित्रेण आत्मानं प्रदेशदा तेन सहस्रदानेन पावमान्यप्रणन्तमां प्राजापत्यं पवित्रं ततोऽद्यामवं विरण्मयं तेन ब्रह्मविदाभयं पूतं ब्रह्म पुनीमहे इन्द्रस्सु नीति सकमा पुनातो सोमस्वस्त्यावरुणः समीक्ष्या यमो राजा प्रपुणाभिप्रातमां चतवेदामोद्धगन्त्या पुनातो तच्छम्यो रावणीमहे गातुं विज्ञागा गातुं विज्ञपदगे दैवी सस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातवेषजं षण्णो सद्यपदे सञ्चतुष्पदे ॐ शान्तिः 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 प्राच्यां देवार्पितो मार्जगन्तां दक्षिणागां दिशमाशाः पितरो मार्जगन्तां प्रतीच्यां दिशिग्रहा पशवो मार्जगन्तां प्रीच्यां दस्या भवषतगो वनस्पतगो मार्जगन्तामूर्ध्वागां यज्ञः संवत्सरो यज्ञपदन्मार्जगन्तां मदोदराधरेर्नाघेभ्यो मार्जगन्ताम् ॐ अणोरणीयान् महतो महीयानात्मा गुहागां निगतो सुजन्तोः तमकृतं पश्यति वीतशोको धातुप्रसादात् भगवानमीशं
सप्त प्राणा प्रभवन्ति तस्मात् सप्ताचिदः समिदः सप्त जिह्वा सप्त किमे लोका युचरन्ति प्राणा गुहासगां निहिताः सप्त सप्ताम् अतः समुद्रा सर्वेऽस्मान् स्यन्दते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधगौरसाश्च येनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पृथिवी कवीनां षड्प्राणां महिषो मृगाणां सेनागर्भानागस्वधर्मनागं समपवित्रमर्त्ये तिरे भण्डे पुरुणागर्भः विश्वक्सेनागर्भः पुनः पाद्यं पुनरग्यं पुनराचमनीयं समर्पयामि यदा सकं यथास्तमतिष्ठापयां समनार्थं क्षेमाय पुनरागमनाय च शेषाग्रमः सर्वोपचारान् समर्पयामि ओम स्वस्ति नो आममेतामस्विनावकः स्वस्ति देवेर्नर्वणः स्वस्ति भूषा असुरो सातनः स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तगे वयोब्रवामहे सोमं वस्ति भुवनस्य गस्पतिः बृहस्पतिं सर्वागणं वस्तगे एस्तग आदित्यासो भवन्तु नः विश्वे देवानो अद्याहस्तगे वैश्वानरो वसुरग्निस्वस्तगे देवान्द्रवस्ते स्तनो रुद्रपात्रं हासः स्वस्ति मित्रावरुणा स्वस्ति मध्ये रेवती स्वस्ति नगीन्द्रश्चाग्निस्तनोदिते कृते स्वस्ति बन्धा मनोचरेम सूर्या चन्द्रमसा आविव पुनर्दताज्ञता जानता सङ्गावेमहे स्वस्तिगानं तार्क्षमरिष्टने महद्भूतं वागसं देवतानाम् असुरग्नमिन्द्रासकं समत्सो बृहद्यसोणाविवारुहेम अं होमुच माङ्गिर्स्यात्रेयं मनसा चितार्क्षं प्रगातमानुश्रणं प्रपद्येषं भादेश्वरगन्नोऽस्तु शुभगुं शुभम्
इंद्र शुद्धो न आगहि शुद्ध शुद्धा विरोतिभिः शुद्धो रगिंध्रारया शुद्धो मध्य सौम्यः मयि देवा दृढमागजन्तां मय्याशीरस्तु मयि देवभूतिः दैव्या होतारावणिन्तपूर्वेरिष्टास्यामतनुवा सुवीराः उद्दन्यमानमस्य अमेद्यं वा मनुमानस्सगन्तो शुभानुषन्नो माता पृथिवी लोकसाता तत्सदुर्वरेण्यम्बर्गो देवस्य धीमहि दैवो न प्रचोदयात् गतप्रदेको गतयो निरग्नेर्गतैः समिद्धो गतवस्यान्नम् गतपृषस्त्वादृतो वहन्ते गतं पिबन् सगदा यक्षदेवान् आयुर्का अग्नि अभिषादिशानो गतप्रदेको गतयो निरेति गतं पेत्तामुदार्गव्यं पदेव तलदक्षादिमम् अविधेरमुन्यस्व सरस्तेरमुन्यस्व देवसवितप्पसुवा तत्सदर्वरेण्यम्बर्गो देवस्य धीमहि दैवो न प्रचोदयात् ब्रह्मजज्ञानं प्रथमं पुरस्तावसीमदस्वरुचो वेन आवह स भूत्न्यापमास्य विष्टासदस्य नुदस्य वः ॐ ब्रह्माणमावाहयामि प्रजापतिमावाहयामि हिरण्यगर्भमावाहयामि पितामहमावाहयामि ब्रह्मणे नमः इदमासनं सोमाधेनकं सोमर्वन्तमासकं सोमा वीरं कर्मण्यं दधातु साधन्यं वितत्यकं सवेन तस्मै ॐ सोममावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमाय नमः इदमासनं ब्रह्मसोमादिभ्यो नमः पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि ब्रह्मसोमादिभ्यो नमः पुण्यपुष्पैः पूजयामि ब्रह्मसोमादिभ्यो नमः गुरोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावद्धगत्तन्नाकस्तपृष्टेजमानोऽस्तु सप्तऋषीनागं सुकृतां यत्र लोकस्तत्रैवं यज्ञमानचदेहि ॐ प्रोक्ष पात्रादादावमादागान् पवित्रे स्व वैष्णव्ये स्व यज्ञे स्व वायुपूते स्व विष्णोर्मनसा पूते स्व यज्ञस्य पावने स्तः दिवे त्वा अन्तरिक्षागत्वा पृथिव्यै त्वा कोषागत्वा आदित्यव्यञ्जनमसि ऊर्णां प्रसन्त्वास्त्रणामि नमः विष्णोस्तूपोऽसि इति प्राच्यां दक्षिणतो विष्णोस्तूपोऽसि उत्तरतो विष्णोस्तूपोऽसि पश्चिमतो विष्णोस्तूपोऽसि ॐ विष्णुमवाहयामि महाविष्णुमवाहयामि यज्ञमवाहयामि श्रुतासि कृतासि ध्रुवासि तारुणासि वानस्पत्यो देवेभ्यः छन्दस्व पृथिव्यापो गृहीष्यामि ब्रह्मण्णवप्रणेष्यामि यजमानवाचं यच्छ सोमानवप्रणेष्यामि यजमानवाचं यच्छ प्रणययज्ञं देवतावर्धयत्तन्नाकस्य पृष्टेजमानोऽस्तु सप्तऋषीणाकं सुकृतां मित्रलोकत्रयोगमानचदेहि ॐ प्रणयत्वापो देवी संसादयन्तनः संविषन्तां षट्पात्राणि देवयज्ञागी दक्षिणप्रणतो ब्राह्मणेन तीर्थेन प्रजापतिमवाहयामि ब्रह्माणमवाहयामि मवाहयामि अग्निमवाहयामि सोमवाहयामि अग्निशोमानावाहयामि ब्रह्माणमवाहयामि इंद्रमवाहयामि वसुमनावाहयामि मृतमवाहयामि रुद्रानावाहयामि आपाऊपस्पृश्य ॐ श्रीविष्णुमवाहयामि बृहस्पतिमवाहयामि मित्रमवाहयामि वरुणमवाहयामि आदित्यनवाहयामि अश्विनामवाहयामि पूषणमवाहयामि कक्षमवाहयामि सोमवाहयामि औपासनिग्निस्वान् देवान् सर्वदेवानावाहयामि आज्यपात्रे ॐ ब्रह्मणेष्णुरपामि इन्द्रायष्णुरपामि वसुभ्योष्णुरपामि मरुद्भ्योष्णुरपामि रुद्रेभ्योष्णुरपामि आपाऊपस्पृश्याम् ओम श्रीविष्णुरपामि बृहस्पतिष्णुरपामि मित्रायष्णुरपामि पुराणायष्णुरपामि आदित्येभ्युष्णुरपामि अश्विभ्यामिष्णुरपामि पूष्णेष्णुरपामि कक्षे सोमायष्णुरपामि औपासके स्वेभ्यो देवेभ्यो सर्वदेवेभ्योष्णुरपामि आज्यं तत्प्रदर्शयामि चिरं तत्प्रदर्शयामि अग्ने ज्योतिरसि समिधस्समिध स्वाहा अमृतमसिवार्णमसि अन्तर्गं रक्ष अन्तरिता अरातकः प्रत्युष्टकं रक्ष प्रत्युष्टा अरातकः चित्पदे स्थापना त्वच्चिद्रेण वितरणवदो सूर्यस्य हस्वे स्वाहा वाक्पदे स्थापना त्वच्चिद्रेण वितरणवदो सूर्यस्य हस्वे स्वाहा देवस्तादेवतापना त्वच्चिद्रेण सूर्यस्य हस्वे स्वाहा रथं पूर्णाव समिधो गृहीत्वा मूलाग्राभ्याङ्गदग्गस्पर्शयित्वा अभ्यच्छ अक्षत आज्य चिरुभिः इमामे अग्नैष्पकाधेनवः सन्तु इंद्राय नमः अग्नये नमः यमाय नमः निरुतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेसे नमः सहोदसे नमः अजराप्रभे नमः मर्यापते नमः पंक्तिराजे नमः विसर्पणे नमः वैश्वानराय नमः यज्ञपुरुषाय नमः अविधिरमुञ्जस्व नदिरमुञ्जस्व सरस्तिरमुञ्जस्व देवसवितप्रसुवा ओम अयन्तयत्म आत्मदवेदस्तेनेद्य सवर्धस्व हेद्दवर्धगतास्माभिमत्सेनान्नाद्येन समेतय स्वाहा वायुव्यादाग्नेयान्तं प्रदगे स्वाहा।
नैवेद्यादीशानान्तं इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा आपाउपस्पृश्यां श्रीविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अशुभ्यां स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा अक्षय सोमाय स्वाहा औपासनयज्ञाय स्वाग्निस्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिघारिकाचरं सावित्र्या गृहीत्वा जक्वा व्यागतिर्जुहोति ओं भूस्वाहा ओं भवस्वाहा ओं शवस्वाहा ओं बुद्भुस्वस्वाहा हरिते नमः कुस्तादे नमः कुस्तादस्ते नमः कुस्तादेव सविधप्रासावीः प्राणानागम्यास्यां श्रोतो श्रीशिरपुनः वैवाकमहोत्सवाङ्गम् औपासनाग्नौ आघारान्ते स्वदोषप्रायश्चित्तार्थं मतो देवैष्णवतिर्होष्ये हरितिर्मन्यस्वा मुदिर्मन्यस्वा सरस्तिर्मन्यस्वा देवसवितप्रसवां मों मतो देवा अवन्तनतो विष्णुचक्रमे पृथिव्यास्पृता विस्वाहा इदं विष्णुचक्रमे त्रिधानदेपदं समोढमस्य वाकं सुरे स्वाहा त्रीणि वदाचक्रमे विष्णुर्गोपादाभ्यः रुदर्माणधारयन् स्वाहा विष्णोः कर्माणि पश्यतो अवतानि पुष्पदे इन्द्रस्य गज्जस्सका स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः द्विजक्षरागतग् स्वाहा तद्विप्रासो पञ्चमो जाग्रवाकं वस्मिन्दते विष्णोर्यत्परमं पदग् स्वाहा ओं भूस्वाहा ओं भुवस्वाहा ओं शवस्वाहा ओं भूर्भुवस्वस्वाहा हविते नमः कुस्तादे नमः कुस्तादस्ते नमः कुस्तादेव सविधप्रासावीः మీ ఇద్దరి విభవాలు మేము చూడవలదా ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా మీ ఇద్దరి విభవాలు మేము చూడవలదా ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా తలమోచి ఎవ్వరైనా తమవారైనా వారిని పిలువక తాము తామే పెండ్లాడేరా తలమోచి ఎవ్వరైనా తమవారైనా వారిని పిలువక తాము తామే పెండ్లాడేరా అలరి శ్రీ వెంకటేశాడకు మము రప్పించి పలసినట్టు గరుడ ధ్వజమెత్తవయ్యా మీ ఇద్దరి విభవాలు మేము చూడవలదా ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా చెంది ఊడిగపు వారు సేవ సేయకెవ్వరైనా అందముగా ఏగు పెండికి అంగమించేరా చెంది ఊడిగపు వారు సేవ సేయకెవ్వరైనా అందముగా ఏగు పెండికి అంగమించేరా అందపు శ్రీ వెంకటేశాడకు మమ్ము రప్పించి విందులతో నిట్టే తిరువీధులేగవయ్యా మీ ఇద్దరి విభవాలు మేము చూడవలదా ఈ ఎడమము మన్నించి ఇంత చేయవయ్యా పేరుకొని తమ వద్ద బేరటాండ్లు పొడగాను సారి పెండ్లాడకున్న సంతసమౌనా పేరుకొని
प्रजापतिस्त्रियां वशः मुष्कयोर्दधात् कामस्य तृप्तिमानन्दं तस्याग्ने भाजगेहमा मोदप्रमोद आनन्दः मुष्कयोर्निहितः समः सुमङ्गलेरियं मनोर्हिमागुं समेतपश्यता सौभाग्यमस्मै दत्त्वागाधास्तं विपरेतना यमान्तमिन्द्रमेद्वः सुपुत्रागुं सुभगाङ्कुरो दशास्यान् पुत्रानादेहि पतिमेकादशं कृधि अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्या प्रमदसत्याभ्रयमास्य महाजलोकस्य मध्ये परिभ्रममानानामनेककोटिब्रह्माण्डानां एकतमे पृथिव्यप्तेजो वायुराकाशमदहङ्कारव्यक्ताव्यक्तसप्तावर्णीरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्तिश्रीवराह कूर्मानन्ताष्टदिग्गजो परिप्रतिष्ठितानाम् अतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानामूर्ध्वभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानाम् अधोभागे महानालागमानस्य फणिराशेषस्य सहस्रपनामणिमण्डलमण्डिते ऐरावत पुंडरीक वामन कुमुदांजन पुष्पदंत सार्वभौम सुप्रतीकाख्य अष्टदिग्दंति शुंडात्तंडोत्तंभिते अमरावती तेजोवती संयमनी रक्षोवती सिंधुमती गंधवत्यलकावती यशोवतीति अष्टदेवपुरी विराजिते इंद्राग्नेयमनिरति वर्णवायु कुबेर ईशानाख्य अष्टलोकपालक परिपालिते लोका लोकाचलवलिते लवनेक्षु सुरात्रिप्रतिक्षीरशुद्धोदकाख्य सप्तार्नवपरिवृते जम्बो प्लक्ष कुशक्रौंच साकसाल्मली पुष्कराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलय विंध्य पारिगात्राख्य सप्तकुलपर्वत विराजिते भारत किंपुरुष हरीलावर्त भद्राश्वकेतुमाल हिरण्यकर्मणकुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे इन्द्रकशेरुताम्रकबस्ति पुन्नागगन्धर्व सौम्यवर्णभरताख्य नवकण्डानां मध्ये भरतखण्डे महासरोरुहाकार 50,000,000,000 विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवंती कुरुक्षेत्र समुद्रेकागा पूर्वदिग्भागे मेरोर्दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे वेंकटाचले सकल देवता सन्निधौ मम अनेक जन्मसु हिगजन्मनि च एतक्षणपर्यन्तं बाल्ययौवन कौमारवार्धकेषु रकसे प्रकाशे च आवृत्त अनावृत्त महापातक समशीर्तक्षगार्धं दशपूर्वेषां दशापरेषां मध्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहितधामातपसङ्गातकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य श्रीहरलोके निवासित्यर्थं द्विगुणीकृत अग्निष्टोमतिरात्राप्तोर्याम शान्तमन वाजपेय पौण्डरीकाश्वमेधादि कथकृतो पुण्यफलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यमिति चतुर्विधमोक्षफलसिद्ध्यर्थं श्रीविकनो मुनीन्द्रमतानुसारिभिः भृग्वादिर्मन्वादिर्वसिष्ठादिभिः दिव्यमहर्षिभिरुक्त गृह्यधर्मशास्त्र पुराण इतिहास प्रतिपाद कन्यादान कल्पोक्त सकल फलावाप्यर्थं कन्यादानं करिष्ये। अस्य श्रीमदादिनारायणस्य अनेककोटि ब्रह्माण्डनायकस्य अनंत कल्याण गुणगण गांभीर्यस्य दिव्यमंगल विग्रहस्य सुदर्शन पांचजन्य कौमोदकीरंदक शार्ंगादि दिव्य पंचायतरस्य श्रीमतो वैकुंठनायकस्य श्रीमद्वैगार्षभवच्छास्त्रोक्तमार्गेण आंगेश भारगस्पत्य भारद्वाजत्रगांशय प्रवरान्मुत भारद्वाज गोत्रोद्भवस्य पंचव्यूहभेदेन प्रवर्तमानस्य
परतत्त्वविभवव्यूह अन्तर्गामी अर्चावतारस्वरूपस्य श्रीमहाविष्णोः परब्रह्मणो नप्त्रे आंगे स भारगस्पत्य भारद्वाजत्रयानुषय प्रवरान्वित भारद्वाजगोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृतिः स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्तिस्तदे कारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आंगेर्ष भारगस्पत्य भारद्वाजत्रयानुषय प्रवरान्वित भारद्वासगोत्रोद्भवस्य समस्तदेवता निकुटमकुटमणिगण विजृम्भित पादारविन्दस्य श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राय आंगेर्ष भारगस्पत्य भारद्वाजत्रयानुषय प्रवरान्वित भारद्वासगोत्रोद्भवाय भक्तलोकपरिपालनाय किरीटहार केयूर दिव्याभरणभूषिताय श्रीवत्साङ्कितवक्षस्काय दिव्यकौस्तुभालङ्कृताय दिव्यपीताम्बरधराय दिव्यमाल्यशोभिताय प्रपन्नपारिजाताय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्याद्भुतनित्ययौवनस्वभावलावण्य तेजो रत्नाकराय सकलशाखाध्यायिनो अखिललोकपवित्रगोत्राय श्रवणनक्षत्रे मकररासौ जाताय श्री श्रीनिवासस्वामी परब्रह्मणे वराय ऋग्वेदाध्यागिनीं भार्गवच्छवन आप्तमान औरवेदल पंचार्षय प्रवरान्वित भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं प्रातुनां सुराङ्गना संसेवितपादारविन्दां श्रीमहाविष्णोः वक्षस्त्रनिवासिनीम् आनन्दगुणात्मिकां मूलप्रकृतिरूपाम् उत्तरबलविनक्षत्रे कन्यारासौ जातां भृगोः सङ्कल्पतनकां श्रीदेवी नाम्नियुमां कन्यां प्रणीमहे दास्यामि कास्यपावत्सारणिद्रवत्रयानुषय प्रवरान्वित काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सकलसुराङ्गना संसेवितपादारविन्दां श्रीमहाविष्णोः अत्यन्तमनोहरीम् अत्यन्तसौन्दर्यवतीं बहुश्यामलाङ्गी रेवती नक्षत्रे मीनरासौ जातां कश्यपप्रजापतेः सङ्कल्पतनकां भूदेवी नाम्निमां कन्यां मणिमहे दास्यामि कन्यां कनकसम्पन्नां कनकाभरणैर्युतां दास्यामष्टवेतोभ्यं ब्रह्मलोकजिगीषया कन्यां स्वलङ्कृतां साध्वीं श्रीरागसमेधसे जगतोऽहं प्रगच्छामि धर्मकामार्थसिद्धये विश्वम्बरा सर्वभूता साक्षिणः सर्वदेवताम् इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तस्य मुहूर्तोऽस्तु।
प्रजापतिः स्वामकं राजानमसृजत तन्त्रगो वेदान् वसृज्यन्त तान् हस्ते कुरुताम् अदः सीता सावित्री श्रीदेव्यै नमः माङ्गल्यधारणं करोमि। उदिरमन्यस्व सहस्तिरमन्यस्व
देवसवितप्रसुमाम् ॐ अग्निरयितप्रथमो देवतानागंसोऽस्य प्रजां नयितमृत्युपाशात् तदयगुं राजामृतां विधे यज्ञस्त्रे पौत्रमगन्नरोधात् स्वाहा इमामग्निस्त्रागतां गार्गवत्यप्रजामस्यैन दीर्घमायुः असोऽन्योपस्था जीवतामस्तु माता पौत्रमनिर्वृत्यदाग स्वाहा ॐ भूस्वाहा ॐ भुवस्वाहा ॐ शिवस्वाहा ॐ भूर्भुवस्व स्वाहा हवितेनमग्रस्तादेनमग्रस्तादेवस्तेनमग्रस्ता देवसवितप्रासाभिः प्राणानागम्यास्यां श्रुतो श्रीश्रीनिवासुनः प्रीत्यर्थं वैवाहिकमहोत्सकर्माङ्गमोपासनाग्नौ राजहोमं करिष्ये हवितेनमन्यस्वा स्वस्तिरमन्यस्वा देवसवितप्रसवाम् इमान् लाजानामित्यभिकार्याम् इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवहनात् तदग्नेर्णमन्यताम् इयन्नार्यपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्ताम् ज्ञातयो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवधनात् अग्नेर्णमन्यताम् इयन्नार्यपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्ताम् ज्ञातयो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवधनात् तदग्नेर्णमन्यताम् इयन्नार्युपभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्ताम् ज्ञातयो मम स्वाहा ओम भूस्वाहा ओम भुवस्वाहा ओम शिवस्वाहा ओम भूर्भुवस्वाहा हवितेनमग्रस्तादेनमग्रस्तादेवसवितप्रासाभिः प्राणानागम्यास्यां श्रोतो सिंहासना वैवाहिकमहोत्सकर्माङ्गमोपासनाग्नो सवदोषप्रायश्चित्तार्थं मतो देवैष्णवतिर्घोष्ये हवितेनमन्यस्वा स्वस्तिरमन्यस्वा देवसवितप्रसवान् ओम अतो देवा अवन्तनागतो विष्णुचक्रमे पृथिव्या विस्वाहा इदं विष्णुचक्रमे त्रेधानदे पदं समोणवस्य पाकं सुरे स्वाहा त्रीणि पदाचक्रमे विष्णुर्गोपा अथाभ्यः सुधर्मान् धारयन् स्वाहा विष्णोः कर्माणि पश्यते गतो अवतानि पुष्पते इन्द्रस्य गजस्सका स्वाहा हद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः विवचक्षदागदग्गस्वाहा उद्यप्रासो पण्यवो जाग्रवाकं वस्यबिन्दते विष्णो हरियत्परमं पदग्गस्वाहा ओं भूस्वाहा ओं भुवस्वाहा ओं स्वाहा ओं भूर्भुवस्वाहा अविदेनमग्रस्तादेनमग्रस्ताशास्त्रेनमग्रस्ता देवसवितप्रासाभिः वैवाहिकमहोत्सकर्माङ्गमोपासनाग्नो कर्मसात्पुण्यार्थप्रतिष्ठार्थहोमं करिष्ये हवितेनमन्यस्वा स्वस्तिरमन्यस्वा देवसवितप्रसवान् ओं गितस्य कर्मणो त्रिजं विद्वानि महाकरम् अग्नये स्वाहा अग्नये एन्नादाग स्वाहा अग्नयेन्नपतये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवाधिष्ठकं सर्वत्रैवाधिष्ठं नमस्मै स्वाहा अग्नये अष्टकृते स्वाहा वास्तुपदे नमो वास्तुपतये स्वाहा यन्म आत्मनो मिन्दापुरस्ततः जतवेदावचर्षणि स्वाहा पुनर्दक्षिणात् पुनरन्दरात् बृहस्पतिः परमेश्वरं दक्षात्तवक्षो स्वाहा इष्टेभ्यः स्वाहा पुनर्नष्टेभ्यः स्वाहा बेहषं दृष्ट्यै स्वाहा निष्कृत्यै स्वाहा दौराद्यै स्वाहा दैवेभ्यः स्वाहा तनोभ्यः स्वाहा रज्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा ओं येदो औषधिधीमहि स्वाहा समिदसीते सोचिते जोमगिदे स्वाहा यमस्य धीमहि मृत्योर्मे पाहि स्वाहा सूर्यनक्षत्र में पाहि स्वाहा सोमसिद्धं में पाहि स्वाहा वयोर्धीमहि प्राणान् में पाहि स्वाहा ब्रह्मणोधीमहि बुद्धिं में पाहि स्वाहा ओं अग्निर्भुक्तग् स्वाहा वेदिर्भुक्तग् स्वाहा द्योर्भुक्तग् स्वाहा पृथिवीर्भुक्तग् स्वाहा अग्निर्जेन्नग् स्वाहा वेदिर्जेन्नग् स्वाहा द्योर्जेन्नग् स्वाहा पृथिवीजेन्नग् स्वाहा ओं सप्तदे अग्ने समिधः सप्त जग्मा सप्तऋषयः सप्तधाम प्रगानि
सप्तहोत्रा सुधात्वा गच्छन्ते सप्तगो नीरा प्रणस्व गतेन स्वाहा सुदानविद्वाननष्टभृतेन पूर्णमाकुतिञ्जः विमनसा प्रजापतये स्वाहा आज्यशेषम् इन्द्रागधो विस्वाहा अग्निस्तृप्यतो वेदस्तृप्यतो ज्योस्तृप्यतो पृथिवीस्तृप्यतो ब्रह्माद्यास्तृप्यन्ताम् अविदेनमग्रस्तादेनमग्रस्तादेवसविदप्रासावि दक्षिणवततामागतान् देवताभ्योमागतासमरास्त्रदृष्टाभ्यां समनार्थं क्षेमाय पुनरागमनागता पूर्णमसि पूर्णं मे भूया सर्वसन्मे भूया सर्वसर्वं मे भूया अक्षरमक्षत्येजोमि अक्षरो मे क्षेष्टाः राज्यां दक्षिणायां प्रतीच्याम् ऊर्ध्वागाम् अतनागां मार्जगन्तां पश्चिमतः परिद्युपनगां दक्षिणतः परिद्युपनगां उत्तरतः परिद्युपनगां पश्चिमतः विष्णोः सुदनमसि दक्षिणतः विष्णोः सुदनमसि उत्तरतः विष्णोः सुदनमसि प्राच्यां विष्णोः सुदनमसि सर्वान् प्रथमोक्त्या ग्रन्थिं विसृज्य अद्भिः प्रोक्ष्य आप्यागन्ताम् इति जुहोति आप्यागन्तामापपोषदगामृतां पृथदगच्छदिवं गच्छतो न वृष्टिमेरगस्वाहा सुद्यन्तां देवसदनकं सुद्यन्तां देवसदनं भूतिस्माते लभते नित्यं सर्वयज्ञकृतं भवेत् यद्देवानां प्रयागिषं तन्मे अस्तु त्रयागिषं दीर्घायुष्माया फलाया हताया पञ्चवत्सरे त्रयागिषम् भूतिस्माते लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निमागतगोर्भूतिः आदित्यः सोमो नमः त्रयाकुशं जमदग्ने कश्यपस्य त्रयाकुशं यद्देवानां त्रयाकुशं तन्मे अस्तु त्रयाकुशं दीर्घायुत्मागा फलागा हतागा पञ्चवत्सरे त्रयाकुशम् आपोगष्टामघापवस्थानवोत्ये साधना आपो जनयता जनः यत्ते यज्ञे तेजस्ते नाहं तेजस्वी भूया संयत्ते यज्ञे वर्चस्ते नाहं वर्चस्वी भूयासं यत्ते मेधां मयि प्रजां मयि सौर्यो भ्राजो ददातु मन्त्रहीनं क्रियाहीनं भक्तिहीनं मुदासनां समयादेव परिपूर्णं दोस्तते काचित्तात्मकानि वै यानि तेषामशेषेणाकृष्णान् स्मरणं परं बुद्ध्यात्मनवा कृते स्ववत् कुलं सकलं परस्मै नारायणाय समर्पयामि सर्वं श्री श्रीनिवासार्पणमस्तु ब्रह्मणे नमः सोमाय नमः पुनः पाद्यं पुनर्घ्यं पुनराचरणीयं समर्पयामि यदास्कं यदास्तमदिष्टाभियक्षेमाय पुनरागमनाय गुडोपहारं समर्पयामि अग्नये नमः आज्योपहारं समर्पयामि अग्नये नमः तत्स ब्रह्मार्पणमस्तु सर्वं श्री श्रीभूमनीडा समेत श्री श्रीनिवासार्पणमस्तु
పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పెట్టనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టడు చీరలు గట్టే పెండ్లి కూతురు. పెట్టనే పెద్ద తురుము పెండ్లి కూతురు, నేడే పెట్టడు చీరలు గట్టే పెండ్లి కూతురు. గట్టిగా వెంకటపతి కౌగిటను, గట్టిగా వెంకటపతి కౌగిటను, వడివెట్టిన నిధానమైన పెండ్లి కూతురు. గట్టిగా వెంకటపతి కౌగిటను, వడివెట్టిన నిధానమైన పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి